श्रीमद्भागवते द्वितीयस्कन्धे अथ प्रथमोऽध्यायः। இரண்டாவது ஸ்கந்தம் முதலாவது அத்தியாயம். ஸ்ரீ பகவானது விராட் ஸ்வரூப வர்ணனம். ஸ்ரீ சுக உவாச்ச வரியானேஷ தே பிரஷ்னः கிருதோ லோகஹிதம் நிருப ஆத்மவித் சம்மதः பும்சாம் ஸ்ரோதவ்யாதிஷு யः பரः श्रोतव्यादीनि राजेन्द्र नृणां सन्धि सहस्रशः अपश्यताम् आत्मतत्त्वं गृहेषु गृहमेधिनाम् निद्रया ह्रियते नक्तं व्यवायेन च वा भयः दिवाचार्तेहया राजन् कुटुम्बभरणेन वा देहापत्यकलत्रादिष्वात्मसैन्येष्वसत्स्वपि तेषां प्रमत्तो निधनं पश्यन्नपि न पश्यति तस्मात् भारत सर्वात्मा भगवानीश्वरो हरिः श्रोतव्यः कीर्तितव्यश्च स्मर्तव्यश्चेच्छता भयम् एतावान् साङ्ख्ययोगाभ्यां स्वधर्मपरिनिष्ठया जन्मलाभः परः पुंसाम् अन्ते नारायणस्मृतिः प्रायेण मुनयो राजन्निवृत्ता विधिशेषतः नैर्गुण्यस्थारमन्ते स्म गुणानुकथने हरेः इदं भागवतं नाम पुराणं ब्रह्मसंहितम् अधीतवान् द्वापरादौ पितोद्वैपायनादहं परिनिष्ठितोऽपि नैर्गुण्य उत्तमश्लोकलीलया गृहीतचेता राजर्षे आख्यानं यदधीतवान् तदहं तेऽभिधास्यामि महापौरुषिको भवान् यस्य श्रद्धददामाशु स्यान्मुकुन्दे मतिः सति एतन्निर्विद्यमानानाम् मकुतो भयं योगिनां नृपनिर्नीतं हरेर्नामानुकीर्तनं किं प्रमत्तस्य बहुभिः परोक्षैर्हायनैरिह वरं मुहूर्तं विदितं घटे तश्रेयसे यतः खट्वाङ्गो नाम राजर्षिर्ज्ञात्वेयत्तामिहायुषः मुहूर्तात् सर्वमुत्सृज्य गतवान् अभयं हरिं तवाप्येतर्हि कौरव्य सप्ताहं जीवितावधिः उपकल्पय तत्सर्वं तावत् यत्साम्प्रदायिकम् अन्तकाले तु पुरुष आगते गतसाद्वसः चिन्त्यादसङ्गशस्त्रेण स्पृहां देहेऽनुये च तं गृहात् प्रव्रजितो धीरः पुण्यतीर्थजलाप्लुतः शुचौ विविक्त आसीनो विधिवत्कल्पितासने अभ्यसेन्मनसा शुद्धं त्रिवृत् ब्रह्माक्षरं परम् मनो यच्छेज्जितश्वासो ब्रह्मबीजमविस्मरन् नियच्छेद्विषयेभ्योक्षान् मनसा बुद्धिसारथिः मनः कर्मभिराक्षिप्तं शुभार्थे धारयेद्धिया तत्रैकावयवं ध्यायेत् अव्युच्छिन्नेन चेतसा मनोनिर्विषयं युक्त्वा ततः किञ्चन न स्मरेत् पदं तत्परमं विष्णोर्मनो यत्र प्रसीदति रजस्तमोभ्यामाक्षिप्तं विमूढं मन आत्मनः यच्छेद्धारणया धीरो हन्ति या तत्कृतं मलम् यस्यां सन्धार्यमानायां योगिनो भक्तिलक्षणः आशु सम्पद्यते योग आश्रयं भद्रमीक्षतः राजोवाच यथा सन्धार्यते ब्रह्मन् धारणा यत्र सम्मता यादृशी वा हरे दाशु पुरुषस्य मनोमलं
श्रीशुक उवाच जितासनो जितश्वासो जितसङ्गो जितेन्द्रियः स्थूले भगवता रूपे मनः सन्धारये धिया विशेषस्तस्य देहोऽयं स्तविष्टश्च स्तवीयसाम् यद्रेतं दृश्यते विश्वं भूतं भव्यं भवच्च सत् आण्डकोशे शरीरेऽस्मिन् सप्तावरणसंयुते वैराजः पुरुषो योऽसौ भगवान् धारणाश्रयः पातालमेतस्य हि पादमूलं पठन्ति पार्ष्णिप्रपदे रसातलं महातलं विश्वसृजोऽथ गुल्भौ तलातलं वै पुरुषस्य जङ्घे वेजानुने सुतलं विश्वमूर्तेः ऊरुद्वयं वितलं चातलं च महीतलं तज्जगनं महीपते नभस्थलं नाभिसरो गृह्णन्ति उरस्थलं ज्योतिरनीकमस्य ग्रीवामहर्वदनं वै जनोऽस्य तपोरराटिं विधुरादिपुंसः सत्यं तु शीर्षाणि सहस्रशीर्ष्णः इन्द्रादयो बाहव आहुरुस्राः कर्णौ दिशश्रोत्रममुष्य शब्दः नासत्यदस्रौ परमस्य नासे घ्राणोऽस्य गन्धो मुखमग्निरिद्धः द्यौरक्षिणी चक्षुरभूत्पदङ्गः पक्ष्माणि विष्णोरहनी उभे च तद्भ्रूविजृम्भः परमेष्टिधिष्ण्यम् आपोऽस्य तालुरस एव जिह्वा छन्दांस्यनन्दस्य शिरो गृह्णन्ति दंष्ट्रायमस्नेहकलाद्विजानि हासो जनोन्मादकरी च माया दुरन्तसर्गो यदपाङ्गमोक्षः व्रीडोत्तरोष्ठोद्धर एव लोभो धर्मस्तनो धर्मपथोऽस्य पृष्ठं कस्तस्य मेढ्रं वृषणौ च मित्रौ कुक्षिः समुद्रा गिरयोऽस्ति सङ्गाः नद्योऽस्य नाढ्योत तनूरुहानि महीरुहा विश्वतनो नृपेन्द्र अनन्तवीर्यश्वसितं मातरिश्वा गतिर्वयः कर्मगुणप्रवाहः ईशस्य केशान् विदुरम्बुवाहान् वासस्तु सन्ध्यां कुरु वर्यभूम्नः अव्यक्तमाहुर्हृदयं मनश्च स चन्द्रमाः सर्वविकारकोशः विज्ञानशक्तिं महिमामनन्ति सर्वात्मनोऽन्तःकरणं गिरित्रम् अश्वाश्वदर्युष्ट्रगजानखानि सर्वे मृगाः पशवः श्रोणिदेशे वयांसि तद्व्याकरणं विचित्रं मनुर्मनीषा मनुजो निवासः गन्धर्वविद्यातरचारणाप्सरः स्वरस्मृतिरसुरानि कवीर्यः ब्रह्माननं क्षत्रभुजो महात्मा विडूरुरङ्घ्रिश्रितकृष्णवर्णः नानाभिधाभिज्यगणोपपन्नो द्रव्यात्मकः कर्मवितानयोगः इयानसावीश्वरविग्रहस्य यः सन्निवेशः कथितो मया ते सन्धार्यतेऽस्मिन् वपुषिस्तविष्ठे मनस्वबुद्ध्या नयतोऽस्ति किञ्चित् स सर्वतीवृत्यनुभूत सर्व आत्मा यथा स्वप्नजनेक्षितैकः तं सत्यमानन्दनिधिं भजेत नान्यत्र सज्जेत्यत आत्मपातः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे महापुरुषसंस्थानुवर्णने नाम प्रथमोऽध्यायः। हरे नमः हरे नमः हरे नमः।